मंत्र खत्म होने से पहले दुश्मन खत्म। ऐसे तो कहा जाता है कि पापियों को नाश करने के लिए सूर्यदेव का थोड़ा सा किरण ही काफी होता है भक्तों। लेकिन पापियों के टोली में रहने वाले शत्रुओं को नाश करने और उससे जल्दी छुटकारा पाने के लिए शास्त्रों में कुछ मंत्रों को बताया गया है। क्योंकि पापियों की लंबी लाइन में खड़ा दुष्ट शत्रु अपनी दुष्टता से आहत करना तब तक नहीं छोड़ता है जब तक उसे सूर्य पुत्र शनिदेव के द्वारा कर्म फल नहीं प्राप्त होता है। अगर आप भी अपने दुष्ट पापी शत्रुओं को उसके कर्मों का फल अतिशीघ्र दिलाकर उन सभी शत्रुओं से मुक्त होना चाहते हैं जो आपके प्राणों के पीछे नहा धोकर पड़ा हो, आपका जीना दुश्वार कर दिया हो, आपका बहुमूल्य चीज छीन चुका हो या छल करके हड़प लेना चाहता हो, तो अपनी चिंता को त्याग कर धैर्य के साथ सही कर्म करते रहे और जब भी मौका मिले सूर्यदेव के इस प्रभावशाली एवं कल्याणकारी महामंत्र उच्चारण पाठ को पूरा 108 बार जरूर सुने। सूर्यदेव के इस प्रभावशाली मंत्र के प्रभाव से आपके जीवन से सभी शत्रु बहुत जल्द खत्म होगा और सभी सुखों की प्राप्ति होने लगेगी। उच्चारण पाठ सुनते समय सूर्यदेव का ध्यान करते हुए शत्रुओं से मुक्ति और सभी मनोकामनाओं को पूर्ण करने की विनती करते हुए नियम अनुसार एक माला जाप यानी मंत्र संख्या पर अपना ध्यान केंद्रित करते हुए मंत्र उच्चारण पाठ को पूरा 108 बार जरूर सुने। सूर्यदेव आपके जीवन को शत्रु से मुक्त करके नई ऊर्जा का संचार शीघ्र करेंगे भक्तों। मंत्र उच्चारण पाठ को श्रद्धा भाव से पूरा श्रवण करें। विकर्तनो विवस्वाच मार्तंडो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दतु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वाच मार्तंडो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दतु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वाच मार्तंडो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दतु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वाच मार्तंडो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दतु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वाच मार्तंडो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दतु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वाच मार्तंडो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दतु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः।
विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचिः सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचिः सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचिः सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचिः सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचिः सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचिः सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचिः सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचिः सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचिः सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः।
विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः।
विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचिः सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दतु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचिः सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दतु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचिः सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दतु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचिः सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दतु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचिः सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दतु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचिः सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दतु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचिः सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दतु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचिः सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दतु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचिः सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दतु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः।
विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः।
विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचिः सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचिः सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचिः सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचिः सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचिः सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचिः सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचिः सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचिः सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचिः सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः।
विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः।
विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः।
विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः।
विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः।
विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचि सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थान सम्भूतां पीडां दातु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः।
विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचिः सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दतु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचिः सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दतु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचिः सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दतु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचिः सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दतु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचिः सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दतु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचिः सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दतु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचिः सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दतु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचिः सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दतु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचिः सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दतु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचिः सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दतु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः।
विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुर्मुहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्त्रः तपन्नस्तापनश्चैव शुचिः सप्ता स्ववाहनः ग्रहाणामादिरादित्यो लोकलक्षणकारकः विषमस्थानसम्भूतां पीडां दतु मे रविः शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। अगर आप इस वीडियो से संतुष्ट हैं और आपको ये वीडियो लाभप्रद लगा हो तो वीडियो को लाइक करें, दोस्तों को शेयर करें और चैनल को सब्सक्राइब करके दरबार की घंटी जरूर बजा दें भक्तों, ताकि आपके जीवन को सुखमय बनाने वाली नोटिफिकेशन सबसे पहले आप तक पहुंचे। धैर्य रखें और सही कर्म करते हुए भगवान पर भरोसा रखें। भगवान सूर्यदेव आपको शत्रुओं से मुक्त करके आपकी सभी मनोकामनाओं की पूर्ति शीघ्र करेंगे भक्तों।